വാക്യപദീയം പ്രമാണത്വേന അവതാരയതി. പരതോ ഭിദ്യത്തെ സർവം ആത്മാതു ന വികമ്പത്തെ പർവ്വതാദിസ്ഥിതിസ്തസ്മാത് പരരൂപേണ ഭിദ്യത്തെ. ആത്മനഃ ക്രിയാന്വയത്വം നാസ്തി, ആത്മനഃ ക്രിയാ നാസ്തി, ഉത്പത്തി നാസ്തി, വിനാശോ നാസ്തി, കിമപി ആത്മാ ന കരോതി, നിർഗുണഃ നിഷ്ക്രിയഃ. एवं तर्हि कथं वर्तमानत्वं भूतत्वं भविष्यत्वं च आत्मनि आरोप्यते. तत्र वाक्यपदीयकारः भर्तृहरिः वदति परतो भिद्यते सर्वं. परतः नाम अन्यत् वस्तु. एवञ्च अन्यस्य वस्तुनः क्रियासम्बन्धेन सर्वं भिद्यते. एवञ्च कालकृतभेदः यस्य कस्यचित् वस्तुनः निर्णीयते अपरस्य क्रियाम् आश्रित्य. यथा वयं सूर्यस्य चन्द्रस्य च क्रियाम् आश्रित्य कालविभागं कृत्वा एकस्य वस्तुनः एकस्य पुरुषस्य वा कालं वदामः. तद्वत् परतो भिद्यते सर्वं. सर्वं वस्तु सर्वं द्रव्यम् अन्यतः अन्यस्मात् हेतोः अन्येन भिद्यते. आत्मा तु न विकम्पते. आत्मा न विकम्पते, आत्मा न स्पन्दते, अर्थात् आत्मनः क्रियायोगो नास्ति. पर्वतादिस्थितिस्तस्मात् पररूपेण भिद्यते. पर्वताः तिष्ठन्ति, पर्वताः आसन्, पर्वताः अतिष्ठन्, पर्वताः स्थास्यन्ति इति व्यवहारः पररूपेण अन्यस्य रूपेण अन्यस्य क्रिया सम्बध्य भिद्यते. अतएव राज्ञां सम्बन्धेन पर्वताः तिष्ठन्ति. भूतकाले पूर्वं विद्यमानां राज्ञां सम्बन्धेन पर्वताः अतिष्ठन्. आगामिकाले ये राजानः भविष्यन्ति तेषां क्रियायोगेन पर्वताः स्थास्यन्ति इत्यादि व्यवहाराः. एवञ्च परस्य रूपेण भिद्यते, परस्य क्रिया भिद्यते इत्याद्यर्थः स्वीकार्यः. वाक्यपदीयकारः वर्णयति. भाष्यं तत्र तस्य वचनं भाष्यकारस्य मतानुसारेण भवति इति सत्यं. परन्तु वार्तिककारस्य भाष्यकारस्य च वाक्यानां विशदीकरणं यथा हरिणा क्रियते तदानीं तत्रापि भाषायाः अवगमने क्लेशः भवति इति सत्यमेव. एवञ्च परतो भिद्यते इत्यादि श्रुत्वा परस्य वस्तुनः क्रियायोगेन भेदः भवति इत्यादि अस्माभिः अवश्यं ज्ञातव्यं. तत्र व्याख्यानम् अपेक्षितमस्ति. एवमेव अस्ति. परतो भिद्यते सर्वम् आत्मा तु न विकम्पते पर्वतादिस्थितिस्तस्मात् पररूपेण भिद्यते इति वाक्यपदीये च. पुनः भूषणसारकारः वदति एवं तम आसीत् तुच्चेन अभ्यपिहितं यदासीत् अहम् एकः प्रथमम् आसं वर्तामि च भविष्यामि चेत्यादि श्रुतयोपि योज्याः. श्रुतिषु उपनिषदादिषु यानि वाक्यानि सन्ति, वेदे अपि यानि वाक्यानि सन्ति तेषां विषयेपि एतादृशकालसम्बन्धेन प्रतिपादनम् इष्यते तर्हि एतादृशव्याख्यानं स्वीकरणीयं. तम आसीत्, तमः आसीत्, तमः अपि आसीत्. तमशब्देन अज्ञानमपि उच्यते तर्हि अज्ञानमासीत्. कथं तत्र तादृश
पूर्वव्यक्तिर् राज्ञां वा वस्तूनां वा सहयोगेन तमसः अभावस्य पश्चात् पूर्वं भावस्य पश्चात् अभावस्य च प्रतिपादनं तादृशसम्बन्धेन करणीयमस्ति। तुच्छेन अभ्यपिहितं यदासीत् यद् तस्मिन् काले यद् आसीत् पुरातनकाले तम आसीत् तमसा गूढम् अग्रे इत्यादि वयं वदामः। तत्र यद् सद् आसीत् तद् तुच्छेन अभ्यपिहितम् आसीत्। तुच्छेन अभ्यपिहितं पिहितम् अपिहितं नाम पिहितम् इदानीन्तनकाले। एवञ्च तत्र तुच्छेन इत्यस्य अज्ञानेन इत्यत्र अज्ञानेन आवृतमासीत्। तत्र अपि आसीत् इति भूतकालप्रयोगः एवं रीत्या योजनीयः। अहम् एकः प्रथमम् आसम्। अहम् एकः आत्मनः विषये एवं प्रतिपादनमस्ति। अहम् एकः आत्मा एव प्रथमम् आसम् तादृशरीत्या व्यवहारः अस्ति। वर्तामि च भगवतः आत्मनः एवं व्यवहारः एकः अहम् एकः प्रथमम् आसम्। वर्तामि च वर्तामि इति आशप्रयोगः वेदे एवम् अस्ति। इदानीं तर्हि वर्ते इति भवितुमर्हति। एवम् अहं वर्तामि अहं वर्ते इत्यस्ति। एवं तादृशप्रयोगः अपि अस्ति। भविष्यामि च इति प्रयोगः अहम् एकः प्रथमम् आसम् अहं वर्तामि अहं भविष्यामि अहम् एकः भविष्यामि अहम् एकः वर्तामि इत्यादि व्यवहारः अपि इत्यादि श्रुतिव्यवहारः अपि एवमेव व्याख्येयः। पुनः ललादेः वाचकाः ललादेः इत्युक्ते ललाद्यादेशाः ललादीनाम् आदेशाः वर्तमानादिकालानां द्योतकाः इति पक्षः अत्र उच्यते। वाचकाः वा द्योतकाः वा तत्र वर्तमानत्वादि लडादिभिर्द्योत्यते। क्रियासामान्यवाचकस्य तद्विशिष्टे लक्षणायां लडादेस्तापरिग्राहकत्वेन उपयोगात्। भवति इत्यादि प्रयोगः अस्ति। एवञ्च क्रियासामान्यं तद् एवं क्रियासामान्यवाचकस्य तद्विशिष्टे लक्षणायां तद्विशिष्टे लक्षणा भवति। एवं लडादेः तात्पर्यग्राहकत्वेन उपयोगः। लडादिव्यवहारः एवञ्च सामान्यवाचकः अत्र अस्ति। वर्तते इत्यादि तत्र क्रिया विशिष्टे एवं तस्य भूतकालविशिष्टत्वं वा वर्तमानकालविशिष्टत्वं वा इत्यादि तस्यैव अर्थः अस्ति। तत्र तद्विशिष्टे लक्षणा एव भवति। तत्र लडादेः किं लडादिः तात्पर्यग्राहकं भवति। तात्पर्यग्राहकम् एवञ्च यदि वर्तते इति प्रयोगः अस्ति इति प्रयोगः तत्र सर्वत्रापि लडादादेशस्य अर्थः वाच्यार्थः अस्ति कर्तृकर्मसंख्या कालाः इति। परन्तु अत्र वर्तते अस्ति गच्छति इत्यादि स्थलेषु वर्तमानकालत्वं यत् प्रतीयते तद् वस्तुतः लक्षणया लिप्यते। एवञ्च तत्र द्योतकत्वमेव लकारस्य। एवञ्च वर्तमानकालत्वं वर्तमानकाले व्यापारः भवति इति वयं जानीमः।
ലകാരസ്യ ലട്ത്വം അവഗമ്യ. അന്വേ വ്യതിരേകാഭ്യാം തദ്രൂപം ലടാതി വാച്യമേവ. പുനഃ അന്വേ വ്യതിരേകാഭ്യാം തദ്രൂപം തത്ര ലടാതിരൂപം തത്ര പ്രത്യാദിരൂപം അന്വേ വ്യതിരേകേണ വയം കുർമഃ തത്ര കാലഃ ലടാദ്യർത്ഥസ്യ വാച്യത്വം സ്വീകുർമः. अन्ये व्यतिरेकेण वाच्यत्वं स्वीकुर्मः. एवं वाचकः इति वयं स्वीकुर्मः तर्हि अन्ये व्यतिरेकेण यतः पचति इत्युक्ते तत्र वर्तमाने लट् भवति. ति इत्यस्य अन्वये सति वर्तमानकालत्वमस्ति. अपाक्षीत् इत्यत्र व्यतिरेकः अस्ति लटः, तत्र वर्तमानत्वं नास्ति. अतः वर्तमानत्वं वाच्यम् इति वयं स्वीकुर्मः. एवं न स्वीकुर्मः तर्हि को वा दोषः? भूषणसारकारः वदति अन्यथा प्रत्ययानां वाचकत्वविलोपावत्तिरित्यपि पक्षान्तरम्. एवम् एकः पक्षः इति द्योत्यत्वमेव वर्तमानत्वं, वर्तमानकालस्य द्योत्यत्वं. न केवलं वर्तमानकालस्य लकारादीनां ये अर्थाः तेषां द्योत्यत्वमेव इति स्वीकुर्मः तर्हि एवं तर्हि प्रत्ययाः किमर्थाः? प्रत्ययाः किमर्थाः? एवञ्च प्रत्ययानां वाचकत्वविलोपापत्तिः. एवं तर्हि सर्वेषां प्रत्ययानाम् एवं द्योतकत्वं वयं शक्नुमः वक्तुं शक्नुमः. तर्हि प्रत्ययानां वाचकत्वविलोपापत्तिः, वाचकत्वं लुप्तं स्यात् इति पक्षान्तरमस्ति. एवञ्च क्वचित् वाचकत्वं क्वचित् द्योतकत्वम् इत्याद्यपि कैश्चित् व्याख्यायते. अस्तु नाम वल्य लडर्थविषये विचारं कृत्वा इदानीं अनन्तरलकारः लिट् भवति. लकारेषु लट् प्रथमोक्तः, तदनन्तरं लिट्. लिडर्थमाह परोक्षे परोक्षे लीड् इति सूत्रात् कालस्तावद् अद्यतन अनद्यतनभेदेन द्विविधः. द्विविधोऽपि भूतभविष्यद्रूपः. तत्र अनद्यने भूते परोक्षे लीड् इत्यर्थः. तेन अनद्यतने भूते अनद्यने भविष्यति भूतेऽप्यपरोक्षे च न लिट् प्रयोगः. परोक्षत्वञ्च साक्षात्करोमि इत्येतादृशविषयताशायि विषयत्वम् एवं शाल्यविषयत्वं परोक्षे लिट् इति सूत्रं. तत्र कालस्य द्विविधत्वं स्वीक्रियते, अद्यतनत्वम् अनद्यतनत्वञ्च. अद्य इति व्यवहारे कालः अस्ति. तस्मिन् काले यः वर्तते सः वर्तमानः. एवञ्च कालस्य तादृशभेदं कुर्मः तर्हि अद्यतनकालः. तत्र द्विधा अस्ति. तत्रापि चिन्ता. उदयादुदयान्तं हि सर्वत्र दिनकल्पना इत्युक्तरूपेण सूर्योदयादारभ्य सूर्यास्तमयपर्यन्तं यस्मिन् दिने वयं वदामः तस्मिन् दिने सूर्योदयादारभ्य
ഉദയാത് സൂര്യോദയപര്യന്തം ആഗാമിദിനെ സൂര്യോദയപര്യന്തം യഹ കാലഃ അസ്തി സഹ അദ്യതനകാലഃ ഇതി ഏകഃ പക്ഷഃ. ഉദയാത് ഉദയാന്തം ഹി സർവത്ര ദിനകൽപ്പന ഇതി പക്ഷേ. ഗതരാത്രേः പശ്ചാർത്ഥേന ആഗാമിന്യാः പൂർവാർത്ഥേന ച സഹിതഃ കാലഃ അദ്യതനഃ ഇതി അപരഃ പക്ഷഃ. അർദ്ധരാത്രാരഭ്യ പൂർവാർദ്ധരാത്രാരഭ്യ ആഗാമ്യർദ്ധരാത്രപര്യന്തം അദ്യതനം സഹ കാലഃ അദ്യതനകാലഃ ഇതി പക്ഷഃ. അദ്യതനകാലസ്യ നിർണയേ സതി തദ്ഭിന്നഃ കാലഃ അനദ്യതനകാലഃ. അനദ്യതനകാലः ഭൂതരൂപः अस्ति, भविष्यद्रूपः अस्ति. अद्य न वर्तते, ततः पूर्वमासीत्, तर्हि अनद्यतनम्. अद्य नास्ति, ततः परं भविष्यति, तर्हि अनद्य न भविष्यत्. एवम् अनद्यतनभूतमस्ति, अनद्यतनभविष्यदस्ति. एवञ्च अनद्यतनकालस्य अनद्यतन इत्यस्य सम्बन्धः भूतेऽपि भवति, भविष्यति अपि भवति. तत्र अनद्यतने भूते परोक्षे लिट् इत्यर्थः. परोक्षे लिट् इत्यत्र अनद्यतने भूते इति अनुवर्तनात् अनद्यतने भूते परोक्षे लिट्. तद्वत् अनद्यतने भविष्यति, आगामि काले भविष्यति, लुट् इति भविष्यति, आगमिष्यति. परन्तु लिट् कुत्र कुत्र, लिटः प्रयोगः कुत्र? लिटः प्रयोगः अनद्यतने भूते एव. अनद्यतने तेन अद्यतने भूते अनद्यतने भविष्यति, भूतेऽप्यपरोक्षे न लिट् प्रयोगः. अद्यतने भूते, अद्य कश्चन बालकः शिशुः जातः. अद्य जातः इति कृत्वा पूर्वम् अद्य किञ्चित् समयात् पूर्वं जातः, तर्हि भूतकाले जातः, परन्तु अद्यतने भूतकाले जातः. तत्र कः लकारः प्रयोक्तव्यः? लिट् प्रयोक्तुं शक्यते वा? नैव. अद्यतने भूते लिट् प्रयोक्तुं शक्यते, अनद्यतने भूते एव प्रयोक्तुं शक्यते. पुनः अनद्यतने भविष्यति, अनद्यतने भविष्यति, भविष्यत्काले लिट् न प्रयोक्तुं शक्यते. परोक्षे अनद्यतने भूते एव लिट् प्रयोक्तुं शक्यते. भूतेऽपि अपरोक्षे च न लिट् प्रयोगः. अपरोक्षे भूते लिट् प्रयोक्तुं न शक्यते. परोक्षत्वं साक्षात् करोमि इत्यादि साक्षात् करोमि इत्येतादृशविषयताशाली ज्ञान अविषयत्वं. साक्षात् करोमि इति अस्माकं ज्ञानमस्ति, तादृशज्ञानस्य विषयः प्रत्यक्षः. तद्भिन्नं परोक्षं. साक्षात् करोमि, यदि अहं शृणोमि तर्हि साक्षात् करोमि,
यदि अहं पश्यामि तर्हि साक्षात् करोमि। एवञ्च यत् ज्ञानविषये अहं साक्षात् करोमि इत्यस्माकं ज्ञानं भवति, तस्य विषयः भवति तर्हि तद् प्रत्यक्षं भवति। तस्य विषयः न भवति तर्हि परोक्षं भवति। न च क्रिया नाम इयम् अत्यन्ता अपरिदृष्टा पूर्वाभिरीभूतावयवा न शक्या पिण्डीभूता निदर्शयितुं। क्रिया अस्ति, क्रिया दर्शनविषया भवति वा? क्रिया न दर्शनविषया। क्रिया नामेयम् अत्यन्तापरिदृष्टा, अस्माभिः न केनापि प्रकारेण दृष्टा। पूर्वापरीभूतावयवा एवञ्च पूर्वावयवस्य परावयवस्य च योगेन अस्ति इति न शक्या पिण्डीभूता दर्शयितुं। तत्र पूर्वापरीभूत अवयवा भवति क्रिया, एवञ्च पूर्वमस्ति परमस्ति किमपि क्रिया अस्ति, परन्तु न शक्या पिण्डीभूता दर्शयितुं। पिण्डं कृत्वा एकं वस्तु वयं यथा दर्शयामः, द्रव्यरूपेण दर्शयितुं शक्नुमः, तद्वत् दर्शयितुं न शक्यते क्रिया। एवञ्च भाष्यकारवचनं भाष्यात् किं भवति? तस्य अतीन्द्रियत्वं, क्रियायाः अतीन्द्रियत्वम्। अतः क्रिया परोक्षा भवति सर्वदा, तर्हि परोक्ष इत्य अव्यावर्तकमिति न शङ्क्यम्। पूर्वपक्षः क्रिया नाम इयम् अत्यन्त अपरिदृष्टा पूर्वापरीभूतावयवा न शक्या पिण्डीभूतान् दर्शयितुम् इति भाष्यात् तस्याः अतीन्द्रियत्वेन, क्रियायाः अतीन्द्रियत्वेन परोक्षे इति अव्यावर्तकमिति न शङ्क्यम्। परोक्षे भूते इति कथनं, क्रिया परोक्षा एव, तर्हि परोक्षे इति कथं वयं वक्तुं शक्नुमः? एवञ्च लिट् कुत्र प्रयोक्तव्यं? परोक्षे इत्युक्तं क्रिया परोक्षा क्रिया भवति सदा। अतः एतादृशकथनेन प्रयोजनं नास्ति। एवञ्च परोक्षे इति अन्यक्रियायाः व्यावर्तकं न भवति। तस्मात् सर्वत्रापि क्रिया परोक्षा एव। पिण्डीभूतायाः निदर्शयितुम् अशक्यत्वेपि अवयवशः साक्षात्करोमीति प्रतीतिविषयत्वसम्भवात्। पिण्डीभूता निदर्शयितुम् अशक्या क्रिया। एवं पिण्डीकृत्य दर्शयितुं क्रिया अशक्या। एवमपि अवयवशः साक्षात्करोमीति प्रतीतिविषयत्वसम्भवात्। अवयवशः क्रियायाः एकैक अवयवम् अथवा क्रियासम्बद्धं वस्तु दृष्ट्वा क्रियां साक्षात्करोमीति प्रतीतिविषयत्वम् अस्ति। एवञ्च मम परोक्षा भवति, मम प्रत्यक्षा भवति क्रिया इत्यादि व्यवहारः अस्ति। यतः कश्चन पचति, कश्चन किमपि खण्डयति, तस्मिन् अवसरे तादृशक्रियाङ्गत्वेन अवयवस्य हस्तादेः अपि प्रयोगः अस्ति। तत् दृष्ट्वा, तत्र स्पन्दादिकं दृष्ट्वा, चलनादिकं दृष्ट्वा क्रियां साक्षात्करोमि इति व्यवहारः। तादृशं किमपि न दृश्यते तर्हि, तादृशस्य साक्षात्करणं नास्ति तर्हि क्रिया परोक्षा भवति।
किं कारणं पश्यमृगो धावति इत्यत्र तस्य दर्शनकर्मता अन्यथा न स्यात्। पश्यमृगो धावति इति व्यवहारः अस्ति। महाभाष्ये भाष्यकारः तिङन्तद्वयस्यापि एकस्मिन् वाक्ये विशेषणविशेषभावेन अन्यः इति दर्शयितुं पश्यमृगो धावति इति वाक्यं वदति। एवञ्च तादृशवाक्यस्य अपि साधुत्वमस्ति। अन्यथा पश्य इति दर्शनकर्मत्वं धावनक्रियायाः कथम्? उत्कलधावनं विशिष्टं धावनमेव पश्य इत्यस्य कर्मत्वेन अन्वयति। मृगः कर्म न इति पूर्वमेव दर्शितं। पश्य मृगं धावति इति प्रयोगः न, पश्य मृगो धावति इति वाक्यम् एकमेव वाक्यम् इत्यादि पूर्वम् अस्माभिः प्रतिपादितं धात्वर्थनिर्णये। एवञ्च गमनक्रिया एव अत्यन्तं विशेषरूपेण या गमनक्रिया मृगस्य अस्ति, उत्कलधावनरूपगमनक्रिया अस्ति, तादृशक्रियाम् एव पश्य इत्याशयः। एवञ्च दर्शनक्रियायाः कर्मत्वं धावनस्य क्रियायाः एवं व्यवहारः अस्ति पश्यमृगो धावति। अतः धावनक्रियायाः अवयवभूतेन क्रिया अङ्गत्वेन दर्शनविषयत्वम् अस्ति इति, साक्षात्कारविषयत्वम् अस्ति इति अवश्यं ज्ञातव्यम्। एवं वाक्यम् अन्यथा पश्यमृगो धावति इत्यत्र तस्याः दर्शनकर्मता न स्यात् इति प्रतिपादि। व्यापाराविष्टानां क्रियानुकूलसाधनानामेवत्र पारोक्ष्यं विवक्षितम्। एवं तर्हि पारोक्ष्यं कस्य तत्र स्पष्टं भवति। व्यापाराविष्टानां क्रियानुकूलसाधनानामेव अत्र पारोक्ष्यं। यदि क्रिया परोक्षा भवति, परन्तु वयं विचार्यामः क्रिया अस्माकं प्रत्यक्षा इति क्वचित्। कश्चन धावति, कश्चन अन्यत् कर्म करोति, कश्चन आरोहति इत्यादिषु पचति, आरोहणं करोति इत्यादि स्थानेषु क्रिया अस्माकं प्रत्यक्षा, वयं क्रियां साक्षात् कुर्मः। कथं? तत्र व्यापारः यस्मिन् अङ्गे भवति, यस्मिन् वस्तुनि अस्ति, यस्मिन् द्रव्ये अस्ति, क्रियानुकूलं तद इति कृत्वा तत्साधनस्य प्रत्यक्षत्वं तत्र। यदि व्यापाराविष्टस्य क्रियानुकूलसाधनस्य परोक्षत्वं भवति तर्हि परोक्षा क्रिया इति वदामः। एवञ्च परोक्षा क्रिया इति व्यवहारे पारोक्ष्यं तत्र व्यापाराविष्ट तदनुकूलसाधनानामेव इति ज्ञातव्यम्। तदेव अत्र विवक्षितमस्ति। अतः न उक्तदोषः। एवं पारोक्ष्यं कथं साधयितुं कथं प्रतिपादयितुं शक्यते इति सन्देहः मास्तु। परोक्ष इत्यस्य व्यावर्तकत्वं कथमिति चिन्ता मास्तु। परोक्ष इत्यस्य क्रियानुकूलसाधनानां पारोक्ष्यमेव अत्र उद्दिष्टम्
അയം പപാചേത്യാദ്യനുരോധാത് വ്യാപാരാവിഷ്ടാനാമിത്യപി വദന്തി. അയം പപാച. തത്ര അയം പപാച ഇതി വ്യവഹാരः अस्ति. एवञ्च क्रिया सर्वत्र परोक्षा भवति तर्हि कथं सर्वत्रापि क्रिया परोक्षा क्रिया भूतकाले भवति तर्हि अयं पपाच इति व्यवहारः. परन्तु सर्वत्र क्रिया एवमेव भवति इति कृत्वा क्रियायाः पारुष्यं न साधयितुं शक्यते. एवञ्च विशेषेण कथयितुं न शक्यते इति ये वदन्ति. सर्वत्रापि एवं भवति. अतः परन्तु पारुष्यं व्यापाराविष्टानाम् एव इति वदन्ति. व्यापाराविष्टानां साधनानां परोक्षत्वम् अस्ति इति कृत्वा एवञ्च पाचकं वयं न पश्यामः. तत्र अग्न्यादिकमपि वयं न पश्यामः. अतः अयं पपाच इति व्यवहारः सम्भवति. इदानीं कश्चन प्रश्नः अस्ति. कथं तर्हि व्यातेने किरणावलीम् उदेनः इति. व्यातेने किरणावलीम् उदेनः. व्यातेने इति लिट् तनुविस्तारे करणे च. किरणावलीम् उदेनः कृतवान् इति. किरणावली नाम ग्रन्थः. तस्य ग्रन्थस्य आरम्भे ग्रन्थकर्ता उदेनः. सः वदति, स्वयमेव वदति, उदेनः किरणावलीं व्यातेने इति. स्वस्य क्रिया स्वस्यैव परोक्षा कथं? स्वक्रियायाः स्वप्रत्यक्षत्वात् इति चेत् एवं तर्हि परोक्षे लिट् इति अस्माभिः वैयाकरणैः उक्तं. तत् स्वीक्रियते तर्हि व्यातेने किरणावलीम् उदेनः इति असाधुप्रयोगः. परन्तु तत्र प्रश्नं कुर्वन्ति, उदेनः एवं कृतवान्, उदेनः महापण्डितः, तेन एवं कृतं, तेन एव उक्तम्, एवञ्च कथं तस्य साधुत्वम् इति चेत् असङ्गतमेव. प्रयोगः असङ्गतः. उदेनस्य वचनम् असङ्गतमेव. व्यासङ्गादिना स्वव्यापारस्य परोक्षत्वोपादनेऽपि बहुतर मनप्रणिधानसाध्य शास्त्रार्थनिर्णयजनक शब्दरचनात्मके ग्रन्थे अनद्यतनत्वातीतत्वयोः विस्तारक्रियायाम् असत्वेन अनद्यतन अतीतत्वयोरभावेन तदर्थकलिडसम्भवात्. तत्र लिट् कुत्र लिट् भवति? अनद्यतने परोक्षे भूते. ग्रन्थं करोति. कीदृशं ग्रन्थं? शास्त्रार्थनिर्णयजनक शब्दात्मकं ग्रन्थं करोति उदेनः. एवं कृतवान् उदेनः. तादृशकरणार्थं मनस्सान्निध्यम् अपेक्षितम्. इदानीं प्रयोगः अस्ति, अहं विललाप सुप्तोऽहं किल विललाप. अहं सुप्तः अहं विललाप. एवञ्च स्वप्ने एतत् सञ्जातम्. एवञ्च स्वापकालः इति कारणेन मम बाह्येन्द्रियैः न ज्ञातम्. मया विलापः कृतः. एवञ्च पश्चात् अन्यैः उच्यते भवान् विलापं कृतवान्.
भवान् विलापं कृतवान्। तदानीं वयं एकः कथयितुं शक्नोति, सुप्तोऽहं किल विललाप। साधु यतः स एव विलापं कृतवान्, परन्तु सः न ज्ञातवान्। एवञ्च निद्रया विलापः तस्य परोक्षः, प्रत्यक्षः नास्ति। पुनः कदाचित् चित्तविक्षेपादिना अपि पारोक्ष्यं सम्भवति। वयं किमपि कुर्मः, तस्मिन् अवसरे अस्माकं मनः अन्यत्र भवति। एवञ्च ज्ञानम् अस्माकं प्रत्यक्षज्ञानं विना वयं किमपि कुर्मः, एवमपि सम्भवति। तद्विषये वयं परोक्षे लिडिति लिट् प्रयोगं कुर्मः। परन्तु चित्तविक्षेपः उदयनस्य आसीद् वा? चित्तविक्षेपः अस्ति तर्हि कथम् एतादृशग्रन्थरचनां कर्तुं सः शक्नोति? एवञ्च अस्मिन् ग्रन्थे शास्त्रार्थनिर्णयः भवति। अन्येषां शास्त्रार्थनिर्णय जननाय उचितः ग्रन्थः प्रणयः इति धिया सम्यक् सर्वमपि विचार्य सः ग्रन्थं करोति। अतः तत्सर्वं तस्य प्रत्यक्षं। तस्य चित्तविक्षेपादिना पारोक्ष्यं नास्ति। स्वावेन ग्रन्थं रचितवान्। यस्मिन् अवसरे सः जागृतः आसीत्, तस्मिन् अवसरे एव ग्रन्थं रचितवान्। एवञ्च रचनाकाले अनद्यतनत्वं नास्ति। यस्मिन् अवसरे सः लिखति, तस्मिन् अवसरे कालः अनद्यतनः इति कथयितुं न शक्यते। एवञ्च अद्यतनकाले विद्यमानः एवं सर्वमपि अर्थजातं प्रत्यक्षीकृत्य स्वबोधेन सः ग्रन्थं रचयति। तस्मिन् ग्रन्थे सः वदति, व्यातेने किरणावलीम् उदेनः। स्वस्य किरणावलीग्रन्थे सः लिखति, व्यातेने किरणावलीम् उदेनः। अतः तेन उक्तं सर्वम् असाधु असङ्गतम्। एवञ्च तस्य प्रयोगः प्रमादः इति अवश्यं स्वीकर्तव्यं। प्रमादेन सः एवम् उक्तवान्। एवञ्च लिडर्थः एवं प्रतिपादितः। अनन्तरं लुडर्थमाह भविष्यति। लृट् भविष्यति। प्रथमं लुडर्थं भवति भूषणसारे। लृडर्थात् पूर्वं सः वदति, भूषणसारे वदति, लुडर्थमाह शोभाविनीति। शोभाविनी अनद्यतने भाविनी इत्यर्थः। श्वः इत्यस्य अनन्तरदिनम् इत्यर्थः अस्ति, परन्तु अत्र श्वः इत्यस्य निरुक्तादिमतेन भावि कालः उद्दिष्टः। एवञ्च श्वः इत्युक्ते वस्तुतः यस्मिन् दिने वयं वदामः तदनन्तरदिने यद् भविष्यति तद्विषये अस्माकं व्यवहारः। परन्तु अत्र कारिकायां शोभाविनी इत्यस्य आशयः भविष्यत्काले। युक्तकारेण श्वः
समाश्वसनीयः कालः। सर्वे आश्वसन्ति मम आगामिकाले सर्वं कुशलं भविष्यति, अतः तस्मिन् अवसरे मया समाश्वसितुं शक्यते। एतावत् पर्यन्तं यद्यत् कष्टमासीत् तत्सर्वं गमिष्यति इति कृत्वा भविष्यत्कालस्य सामान्यतया व्यवहारः श्वः इति। दिनकाले विशेषार्थः अस्ति अनन्तरदिनस्य। यस्मिन् दिने वयं वदामः तदनन्तरदिनमेव श्वः इत्यपि, तथापि अत्र श्वः इति भाविकालस्य सामान्यतः व्यवहारः। एवञ्च श्वभाविनी पुनः अनद्यतने लुट्, अनद्यतने भाविनी इत्यर्थः। अनद्यतने श्वभाविनी नाम अनद्यतने भाविनी, तस्मात् अनद्यतने लुट् इति सूत्रात्। अनद्यतने लुट् इति सूत्रेण यदुक्तं तदेव श्वभाविनी इति कारिकापदेन उक्तम्। यथा श्वो भवितेत्यादौ श्वः भविता। श्वः भविता नाम अद्यतनकालात् परस्मिन् काले भविष्यति इत्यर्थः। श्वः गन्ता, कस्यचन विषये वयं वदामः श्वः गन्ता, पुत्रः श्वः गन्ता। अर्थः अध्ययनकाले न, अध्ययनकालस्य समाप्त्यनन्तरं कस्मिंश्चित् काले सः गमिष्यति इति आशयः। पुनः भविष्यत्काले लृट् भवति। लृडर्थमाह भविष्यति कारिकायां वर्तमाने परेशे श्वभाविन्यर्थे भविष्यति। भविष्यति इति शब्देन लृडर्थं वदति कारिकाकारः। भविष्यत् सामान्ये इत्यर्थः। सामान्ये भविष्यति लृट्। किं कारणं? लृट् शेषे च इति सूत्रात्। यथा खडो भविष्यति इत्यादौ खडः भविष्यति। यदि कश्चन खडः निर्मातुम् आरब्धवान्, तदानीं वयं कथयितुं शक्नुमः घटः भविष्यति। एवञ्च सः मृदादियोगं कृत्वा चक्रादिभ्रमणेन खडस्य निर्माणं करोति। कदाचित् तस्मिन्नेव दिने खडस्य उत्पत्तिः स्यात्, अथवा इदानीं निर्माणं प्रचलति, कदाचित् श्वः भविष्यति, अथवा कश्चन आरम्भं करिष्यति, एवञ्च भाविकाले भविष्यति। एवञ्च श्वः अद्य इति नास्ति, श्वः अपि स्यात्, तर्हि तत्रापि घटः भविष्यति इति व्यवहारः। एवञ्च अद्यतन अनद्यतन साधारणं भविष्यत् लृडर्थः। तत्त्वञ्च विद्यमान प्रागभाव प्रतियोगि समयोत्पत्तिकत्वं। विद्यमान प्रागभाव प्रतियोगि समयोत्पत्तिकत्वम्। अर्थात् इदानीं प्रागभावः भवति कस्यचन वस्तुनः। इदानीं घटः नास्ति, यद्यपि घटस्य निर्माणं प्रचलति अथवा निर्माणम् आरब्धव्यमस्ति, तस्मिन् अवसरे घटः नास्ति इत्यतः घटस्य प्रागभावः अस्ति। एवञ्च
प्रागभावप्रतियोगी समयः प्रागभावस्य प्रतियोगिसमयः अस्मिन् दिने भवितुमर्हति, ततः परमपि भवितुमर्हति। तस्मिन् समये उत्पत्तिः यस्य अस्ति तद् भविष्यत्। तत्त्वमेव एवञ्च अत्र भविष्यत्वं सामान्यभविष्यत्वं विद्यमान प्रागभाव प्रतियोगी कालोत्पत्तिकत्वं विद्यमानः यः प्रागभावः तस्य प्रतियोगी यः समयः प्रतियोगी यः कालः तस्मिन् काले उत्पत्तिः यस्य सः विद्यमान प्रागभाव प्रतियोगी समयोत्पत्तिकः तस्य भावः तत्त्वं विद्यमान प्रागभाव प्रतियोगी समयोत्पत्तिकत्वं तदेव अत्र भविष्यत्वं। भविष्यति लिट् इत्यत्र भविष्यत्वं तदेव। पुनः लेट् लकारः अस्ति। लेडर्थमाह विध्यादौ लेट् भवति। लिङ्गर्थे लेट् सूत्रम्। एवञ्च लिङ्गर्थः इथेमन्त्रामन्त्रादिष्टसम्प्रश्नप्रार्थनेषु लिङ् एवं विध्यादेः तेषु अर्थेषु लिङ् भवति। एवञ्च तस्मिन् अर्थे लिङ्गर्थे लेट् कुत्र छन्दसि लेट् लकारः वेदे भवति। छन्दोमात्रगोचरः लकारः लेट् तस्य अर्थः विध्यादिः एवञ्च विधेः अथवा विधिः वा निमन्त्रणं वा आमन्त्रणं वा आदिष्टं वा सम्प्रश्नो वा तादृशाः ये अर्थाः तेषु लेट् प्रयोगः। पुनः तत्र भेदे यत्र लेट् दृश्यते तत्र लिङ्गर्थः स्वीकर्तुं शक्यते। लेटः स्वरूपं विविधरूपेण अस्ति। तत्र क्वचित् तत्र वक्षत् इत्यादिरीत्या दृश्यते, क्वचित् लड्वदपि दृश्यते। यजति यजाति यजेत इत्यर्थे यजेदित्यर्थे यजति इति प्रयोगः क्वचित् भवति। तस्मिन्नर्थे यजाति इत्यपि प्रयोगः भवति। एवं लेटः रूपं वेदादिषु दृश्यते। तत्र सर्वत्र विध्यादेः अर्थाः वक्तव्याः। अधिकतया विधिरेव अर्थः स्वीकर्तव्यः। विधिः एवं लोडर्थमाह प्रार्थना विध्यादौ प्रार्थनादौ च। तत्र प्रार्थनेति कथनं लोडर्थं प्रार्थनादौ च इति आदिशब्देन विध्याद्याशिषो गृह्यन्ते। एवञ्च लिङ् येषु अर्थेषु भवति तेषु अर्थेष्वपि लोट्। तत्र प्रार्थनापि लिङ्गर्थः। एवञ्च लिङ्गः ये अर्थाः तेषु अर्थेषु लोट् भवति। पुनः आशिष् अपि लिङ् अस्ति। एवञ्च आशीः अपि गृह्यते।
आदिना एवञ्च प्रार्थनादिषु अर्थात् विद्यादिषु एवञ्च आशीः अपि अत्र अन्तर्भवति। अतः विद्यादिषु आशीरर्थे च लोट् भवति। आशिषि लिङ् लोटौ लोट् च इति सूत्राभ्यां तथा अवगमात्। सूत्रमस्ति आशिषि लिङ् लोटौ पुनः लोट् च इति। यथा भवतु ते शिवप्रसाद इत्यादौ भवतु ते शिवप्रसादः तत्र आशीः अस्ति। ते भवतः शिवस्य प्रसादः भवतु इति आशीर्वचनम्। एतयोरर्थो लिङ्गर्थ एव। एतयोरर्थो लिङ्गर्थ एव। एवञ्च लिङ्ग लोट् अनयोः अर्थः लिङ्गर्थ एव। आशिषः अपि लिङ्गर्थ एव। एवञ्च आशीर्लिङ्गः तद्वद् लोट् एतयोः अर्थः लिङ्गर्थः एव। त्रयाणां समानार्थत्वादिति तन्निर्णयेनैव निर्णयः। त्रयाणां समानार्थत्वात्। त्रयाणाम् इत्युक्ते लिङ्गः लिङ्गस्ति पुनः लोडस्ति आशीर्लिङ्गस्ति। एवञ्च त्रयाणां समानार्थत्वात् तत् निर्णयेनैव निर्णयः। एवं तत्रापि लेडर्थं विद्यादिः लोडर्थः लेडर्थः विद्यादिः लोडर्थः विद्यादिः पुनः लोडर्थः लिङ्गर्थः इति कृत्वा अत्र तद्विषयेपि उक्तम् इत्येव।